नमस्कारः। ई स्नातकोत्तर पाठशालायामस्यां भवतां हार्दिकं स्वागतम्। अहं डाक्टर् उपेन्द्र भार्गवः। अद्य वयं ज्योतिषगणितम् इति विषयमधिकृत्य अस्य विषयस्य एकादशतमपत्रस्य सिद्धान्ततत्त्वविवेकस्य प्रथमखण्डस्य एकोनविंशतितमं पाठं पठिष्यामः। अस्य पाठस्य नाम आसन्नमूलम्। वर्गप्रकृति मध्ये वर्गः, मूलं, मूलानयनं च अस्माभिः क्रियते। तत्र मूलस्य आनयनविषये एव, मूलस्य वास्तविकम् आनयनं पुनश्च आसन्नमूलस्य च आनयनम् अस्माभिः कर्तव्यं भवति। अतः तद् आसन्नमूलस्य कीदृशं स्वरूपं, कथं च तस्य आनयनं भवति, काश्च सङ्ख्याः तत्र अभिमताः इत्येतेषां समेषां विषये अस्माभिः पाठेऽस्मिन् बृहद्रूपेण पठ्यते। अस्य पाठस्य अध्ययनेन अस्य अध्ययनस्य कानिचन उद्देश्यानि अपि सन्ति। अतः अस्य पाठस्य अध्ययनेन भवान् आसन्नमूलस्य स्वरूपविषयप्रतिपादने नैपुण्यं प्राप्स्यति। सिद्धान्ततत्त्वविवेकान्तर्गतानां ग्रहगणितीयविषये आगतानां च वर्ग अवर्गात्मकसमाधानं प्रश्नोत्तरमाध्यमेन कर्तुं शक्यते। अवर्गाङ्कस्य मूलानयन सुगमेनैव ज्ञास्यति। वर्गसमीकरणे गणितीयविषयमधिकृत्य तस्य कृत्स्नगणितीयप्रक्रियाज्ञाने दक्षतां प्राप्स्यति। भास्कराचार्यमतप्रतिपादने दक्षो भविष्यति। ब्रह्मगुप्तमतेऽपि आसन्नमूलानयने चतुरः भविष्यति। अस्य पाठस्य परिचयं किञ्चित् वयं पठामः। तेन अस्य आरम्भिकं स्वरूपमेव स्पष्टं भवति। तत्पाठपरिचयः। अस्मिन् पाठे वर्णविधिकथनम् इति सम्यक्तया वर्णितम्। अथ मूलानयनकथनं तस्य आनयनं कथमिति विशेषरूपेण प्रतिपादितम्। भास्कराचार्यवत् आसन्नमूलं, भास्कराचार्यवत् आसन्नमूलस्य आनयनं च इत्यपि प्रदर्शितम्। अपूर्व आसन्नमूलानयनम् इति प्रकारेण तत् प्रदत्तमस्ति। वर्गस्वरूपप्रदर्शनपूर्वकं मूलानयनम् इति विशेषतया प्रस्तुतम्। अथ सावयवाङ्कस्य मूलानयनम् इति प्रकारेण तत् प्रदत्तमस्ति। अथ अवर्गाङ्कस्य मूलानयनविचारः इति सम्यक्तया प्रतिपादितम्। आदौ जिज्ञासा जायते यत् को नाम वर्गः। तदुच्यते समद्विघातः वर्गः कथ्यते। भास्कराचार्येणापि लीलावत्याम् उक्तम्, समद्विघातः कृतिरुच्यतेऽथ स्थाप्योऽन्त्यवर्गो द्विगुणान्त्यनिघ्नाः स्वस्वोपरिष्टाच्च तथा परेङ्कास्त्यक्त्यान्तस्मुत्सार्य पुनश्च राशिम् इति भवतु। नाम इदानीमस्य उदाहरणरूपेण किञ्चित् सखेनवानां च चतुर्दशानां ब्रूहित्रिहीनस्य शतत्रयस्य पञ्चोत्तरस्याप्ययुतस्य वर्गं जानासि चेद् वर्गविधानमार्गम् इति। अत्र भास्कराचार्यः प्रश्नोत्तरमाध्यमेन वर्गाणां विवेचनं करोति। तन्न्यासः नव चतुर्दश द्विनव सप्त एकं शून्य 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 पञ्च इति एतेषां यथोक्तरूपेण करणेन जाताः वर्गाः, यथा नव इत्यस्य वर्गः नवगुणिते सति एकाशीतिः, नाम नवानां वर्गः एकाशीतिः। चतुर्दश इत्यस्य चतुर्दशगुणिते सति एक नव षट् अर्थात् षण्णवत्युत्तर एकशतं चतुर्दशसङ्ख्यायाः वर्गः भवति। पुनश्च द्वि नव सप्त अर्थात् सप्तनवत्युत्तरं द्विशतम् इत्यस्य वर्गः अनया सङ्ख्यया एव गुणिते सति अष्ट अष्ट द्वि शून्यं नव इति भवति। एवं प्रकारेण एकं शून्यं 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 पञ्च इत्यस्याः सङ्ख्यायाः वर्गः
अनया संख्यया एव गुणिते सति एकम शून्यम शून्यम एकम शून्यम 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 द्विपंच एतावन्मितं भवति भवतु नाम इदानीं अस्य पाठस्य कानिचन पारिभाषिक पदानि ज्ञेयानि प्रथमं रेखात्मक मूलं तत्तु करणीगतावर्गाङ्गाः द्वितीयं सावयवः तत्तु अग्रिमावयवसहितो पूर्णाङ्कः तृतीयं व्याघ्रफलं विगतः निर्गतः अग्रिम अवयवः यस्मात् तस्य फलम् अर्थात् निरवयवादिफलम् इति अग्रिमं पदं पदं नाम वर्गमूलं पुनश्च कृतिः समद्विघातः कृतिरुच्यते यथा द्वि द्विगुणितं सत् चत्वारः त्रि त्रिगुणिते सति नव चत्वारः चतुर्गुणिते सति षोडश अर्थात् द्वि द्वयस्य वर्गः चत्वारः त्रयस्य वर्गः नव चतुर्णां वर्गः षोडश अस्य किञ्चित् वृत्तचित्रम् आसन्नमूलानयनविमर्शः अत्र अवर्गाङ्कः वर्गमूलम् आसन्नमूलम् वर्गाङ्कः इति पाठसम्बद्धः शास्त्रे प्रदत्तः मूलश्लोकः अवधानेन ध्यातव्यः स्वासन्नमूलेन हृतादवर्गाल्लब्धिस्तदासन्नपदैक्यखण्डम् यत्तत्स्फुटासन्नपदेन सूक्ष्मं तद्वत्स्फुटासन्नपदं मुहुः स्यात् इति भवतु इदानीम् अस्य श्लोकस्य सरलार्थः ज्ञेयः आसन्नमूलेन हृतात् अवर्गाङ्कात् या लब्धिः तस्याः आसन्नपदस्य च यदैक्यं तस्य खण्डं दलं यत् तत्तेन स्फुटासन्नपदेन हृतादवर्गाङ्कात् लब्धिः या तस्याः स्फुटासन्नपदस्य च यत् दलं तत् सूक्ष्मासन्नपदं ततोऽपि मुहुस्फुटासन्नपदं स्यात् इदानीम् अस्य किञ्चित् प्रवेशार्थम् अस्य उपपत्तिः ज्ञातव्या तत्र तावत् कल्प्यते अवर्गाङ्कः अ अस्य किल रेखात्मकं तावत् पदं प तथा पवर्गः इत्यस्य अ अथवा अ अस्य आसन्नमूलं तु क परन्तु अत्र क इति न्यूनं प इत्यनेन अतः प ऋणं क तत्फलम् इ क इति फलं प ऋणम् इ इत्यस्य अत्र विचार्यते अ चतुर्भक्तं प भवति अथ यदा हरः यदि क तदा लब्धिः अ अंशः क हरः तत्तुल्यं पवर्गः क भक्तः तदपि तुल्यं पवर्गः प ऋणम् इ इत्यनेन भक्ते सति भवतु नाम इदानीं पवर्गः ऋणम् इ वर्गः धनम् इ वर्गः तत् प ऋणम् इ इत्यनेन भक्ते सति तुल्यतां याति पाधनं इ तस्य कोष्ठकं पाधन प ऋणम् इ तदपि कोष्ठकबद्धं धनम् इ वर्गः तत् प ऋणम् इ इत्यनेन भक्ते सति तज्जातं प धनम् इ वर्गः प ऋणम् इ इत्यनेन भक्तः अतः अत्र स्वरूपदर्शनात् स्पष्टमस्ति यत् अवर्गाङ्को हि आसन्नमूलेन भक्तः तदा लब्धिस्तु वास्तवरेखात्मकपदपदान्तयोर्मध्ये पदयोः अन्तरमितात् अधिकान्तरिता वास्तवरेखात्मकमूलात् इति अतोऽत्र आसन्नपदतल्लब्ध्योश्च योगार्धं वास्तवपदादधिकं पूर्वासन्नपदापेक्षया निकटवर्ति च अत एव सूक्ष्मं भविष्यति तथा च ल धनम् आप तद्विभक्तं तत्तुल्यम् एकं द्विभक्ते सति प धनम् ई वर्गः
ಪಾರಿಣಂ ಇ ಇತ್ಯನೇನ ಭಕ್ತಃ ತಜ್ಜಾತಂ ಧನಂ ಪಾರಿಣಂ ಇ ಇತ್ಯೇಕ ಸೂತ್ರಂ. ಪುನಶ್ಚ ಏಕಂ ದ್ವಿಭಕ್ತಂ ತತ್ ದ್ವಿ ಪಾ ಧನಂ ಈ ವರ್ಗಃ ಪಾರಿಣಂ ಇ ಇತ್ಯನೇನ ಭಕ್ತಃ ತತ್ ಕೋಷ್ಠಕಂ ತತ್ತುಲ್ಯಂ ಪಾಧನಂ ಈ ವರ್ಗಃ ತಸ್ಯ ದ್ವಿ ಪಾರಿಣಂ ಇ ಇತ್ಯಸ್ಯ ಭಕ್ತೇ ಸತಿ. ಪರಂತು ಅತ್ರ ಯತಃ ಪಾರಿಣಂ ಇ ತಾವದಗ್ರೇ ಪಾಧನಂ ಇ ಧನಂ ಈ ವರ್ಗಃ ಧನಂ ಪಾರಿಣಂ ಇ ಇತ್ಯಧಿಕಂ ಭವತಿ ಪಾಧನಂ ಈ ವರ್ಗಃ ದ್ವಿ ಪಾರಿಣಂ ಇ ಇತ್ಯನೇನ ಭಕ್ತಾತ್. ಅತಃ ಲ ಇತ್ಯಧಿಕಂ ಯೋ ಏಕಂ ಭಕ್ತೆ ದ್ವಿ ಇತ್ಯನೇನ ಇತ್ಯಸ್ಯ ಯೋಗಾರ್ಧೇನ ಭಕ್ತೆ ಅವರ್ಗಾಂಕೆ ಲಬ್ಧಿರಾಸನ್ನ ಮೂಲಾದಧಿಕ ರೇಖಾತ್ಮಕ ಮೂಲಾದಲ್ಪಾಚ. ಅತಃ ಪುನಃ ಹರಲಬ್ಧ್ಯೋರ್ ಯೋಗಾರ್ಧಂ ಪೂರ್ವಾಪೇಕ್ಷೆಯ ರೇಖಾತ್ಮಕಾಸನ್ನಂ ಜಾತಂ. ಪುನರೇವಂ ಪುನಃ ಕೃತೆಯಂತೆ ರೇಖಾತ್ಮಕ ಪದಾಸನ್ನ ಜ್ಞಾನಂ ಭವತಿ ಇತ್ಯೇವಂ ಏತತ್ ಉಪಪದ್ಯತೆ. ಇತ್ಥಂ ಅಗ್ರೇ ಚ ಇತ್ಥಂ ವ್ಯಕ್ತೇ ಚ ಗಣಿತೇ ಪ್ರೋಕ್ತಮವ್ಯಕ್ತಕೆ ತಥಾ ರೂಪಯುಕ್ತಸ್ಯ ವರ್ಣಸ್ಯ ಕೃತೋ ತದ್ರೂಪವರ್ಣಯೋಃ ವರ್ಗೌ ತದ್ವಿಘ್ನಘಾತಶ್ಚ ತದ್ವರ್ಗಾನ್ ಮೂಲ ಸಾಧನಂ ತದ್ರೂಪವರ್ಣಕೃತ್ಯಶ್ಚ ಪದಯಾರ್ದ್ವಿಘ್ನ ಸಂಗತಿ. ಯದಿ ತತ್ರ ಸ್ಥಿತಾ ತರ್ಹಿ ತೇ ಪದೇ ಏವ ಖಂಡಕೆ ಸ್ವಪದಸ್ಯೇತಿ ತನ್ಮೂಲಂ ಸ್ವೀಯಂ ಖಂಡದ್ವಯಾತ್ಮಕಂ ಇತಿ. ಇತ್ಥಂ ಪೂರ್ವಶ್ಲೋಕೋಕ್ತ ರೀತಿಹಿ ವ್ಯಕ್ತಗಣಿತೇ ಜ್ಞೇಯ ತಥಾ ಅವ್ಯಕ್ತಕೇ ಗಣಿತೇ ತು ವಕ್ಷ್ಯಮಾಣೋ ವಿಧಿ ಯಥಾ ಯಾ ಏಕಂ ಧನಂ ಏಕಂ ತಸ್ಯ ಸಂಪೂರ್ಣ ಕೋಷ್ಠವರ್ಗಃ ಇತಿ. ತಸ್ಯ ಲಬ್ಧಿಃ ಯಾ ವರ್ಗಃ ಏಕಂ ಧನಂ ದ್ವಿಯಾ ಧನಂ ಏಕಂ ಅತಃ ಮೂಲಮಪಿ ಯಾ ಏಕಂ ಧನಂ ಏಕಂ ಇತಿ. ಅಥ ಇದಾನಿಂ ಆಸನ್ನ ಮೂಲಾನಯನಂ ಕರ್ತವ್ಯ. ತಸ್ಯ ಆಸನ್ನ ಮೂಲಾನಯನ ವಿಧೇಹೇ ಶಾಸ್ತ್ರೀಯ ಶ್ಲೋಕಃ ಅವಧಾನೇನ ದ್ರಷ್ಟವ್ಯ. ಷಷ್ಟಿವರ್ಗಗುಣಾದಂಕಾನ್ ಮೂಲಂ ಗ್ರಾಹ್ಯಂ ಯದಾಗತಂ ಸೈಕಶೇಷಂ ಷಷ್ಟಿಗುಣಂ ದ್ವಿಘ್ನಿರ್ಪದೋದ್ಧೃತಂ ಲಬ್ಧಮಾಗತ ಮೂಲಸ್ಯ ಅವಯವಶ್ಚೇತಿ ತತ್ಪದಂ ಷಷ್ಟಿಭಕ್ತಂ ಸಾವಯಂ ಸ್ವೀಯಮಾಸನ್ನ ಮೂಲಕಂ ಇತಿ. ಅಥ ಅವರ್ಗಾಂಕಸ್ಯ ವಸ್ತುತೋ ನಿರವಯವಂ ಸಾವಯವಂ ಚಾಂಕಾತ್ಮಕಂ ಮೂಲಂ ನಹಿ ಭವತಿ ಇತಿ ಪುರಸ್ತಾತ್ ಸ್ವಯಮಪಿ ಗ್ರಂಥಕರ್ತ್ರಾ ಪ್ರತಿಪಾದಿತಮೇವ ತಥಾ ಕರಣಗ್ರಂಥಾದೌ ವ್ಯವಹಾರ ಪ್ರವರ್ತನಾಯ ಸರ್ವನಾಶಾತ್ ಸ್ವಲ್ಪನಾಶೋಪಿ ವರಮಿತಿ ನ್ಯಾಯಾತ್ ತಸ್ಯಾಸನ್ನ ಸಾವಯವ ಮೂಲಾನಯನಮತ್ರ ಕ್ರಿಯತೆ ಯಥಾ ಅವರ್ಗಾಂಕಃ ಅ. ಅತ್ರ ಕಲಾದೌ ಗಟ್ಯಾದೌ ಚ ಷಷ್ಟ್ಯವ್ಯವಗಹಣ ವ್ಯವಹಾರಾತ್ ಈ ಷಷ್ಟಿ ಪ್ರಕಲ್ಪ್ಯ ತತಃ ಮಹತೇಷ್ಟೇನ ವರ್ಗೇಣ ಇತ್ಯಾದಿನ ಕರ್ತವ್ಯ. ಆ ಇತ್ಯಸ್ಯ ಪದಂ ಏಕಂ ಷಷ್ಟಿಭಕ್ತಂ ಅಗ್ರೇ ಚ ತ್ರಿ ಷಟ್ ಶೂನ್ಯಂ ಶೂನ್ಯಂ ಆ ಇತ್ಯಸ್ಯ ಪದಂ ತಚ್ಚ ಆ ಷಷ್ಟಿಭಕ್ತಂ ತಸ್ಯ ಚ ಸಂಪೂರ್ಣಸ್ಯ ಪದಮಿತಿ. ಅತ್ರ ಆ ಇತಿ ಸ್ವೀಕೃತಂ. ಅಸ್ಯಾಸನ್ನ ಪೂರ್ವವರ್ಗಮೂಲಂ ಮು ಇತಿ ತಥಾ ಚ ಆ ಅಸ್ಯ ವಾಸ್ತವಮೂಲಂ ಮು ಧನ ಯಾ ಏಕಂ ಇತಿ. ಅತಃ ಅವರ್ಗಃ ಮೂಲಂ ಮೂಲವರ್ಗಃ ಧನಂ ದ್ವಿ ಮೂಲಂ ಯಾ ಧನ ಯಾ ವರ್ಗಃ ತತಃ ಅವರ್ಗಃ ಋಣಂ ಮೂಲವರ್ಗಃ ತತ್ತುಲ್ಯಂ ದ್ವಿ ಮೂಲಂ ಯಾ ಧನ ಯಾ ವರ್ಗಃ. ಅತ್ರ ಅವರ್ಗಃ ಋಣಂ ಮೂಲವರ್ಗಃ ತತ್ತುಲ್ಯಂ ಶೇಷಃ ಪುನಶ್ಚ ಶೇಷಃ ಶೇಷಃ ತತ್ತು ದ್ವಿ ಇತಿ ಮೂಲಂ ಯಾ ಧನಂ ಯಾ ವರ್ಗಃ ಅಥಾತ್ರ ಸ್ವಲ್ಪಾಂತರಾತ್ ಏಕಂ ಇತಿ ಯಾ ಕಲ್ಪಿತಂ ಇತ್ಯೇವಂ ಪ್ರಕಲ್ಪ್ಯ ಕೇವಲಂ ಯಾ ವರ್ಗಃ ಅತ್ರ ಏವೇಕಂ ಯಾ ಮಾನಮುತ್ಥಾಪ್ಯ ತತಃ ಶೇಷಃ ದ್ವಿ ಮೂಲಂ ಯಾ ಧನಂ ಯಾ ಪಕ್ಷಯೋರನಯೋ ಕ್ರಮೇಣ ಏಕಂ ಇತಿ ಯಾ ಸ್ವೀಕೃತಂ. ಇಮೌ ಸಂಯೋಜ್ಯ ಶೇಷಂ ಧನಂ ಏಕಂ ತತ್ ದ್ವಿ ಮೂಲಂ ಯಾ ಧನಂ ದ್ವಿ ಯಾ
తత్తుల్యం యా ద్విమూలం ధనం ద్వి యా ఏకం తచ్చ శేషం ధనం ఏకం ద్విమూలం ధనం ద్వి ఇత్యనేన భక్తం ఇదం వాస్తవ అవాస్తవ మూలానంతరం తేన వాస్తవ మూలం మూలం ధనం శేషం ధనం ఏకం తద్విమూలం ధనం ద్వి ఇత్యనేన వక్తే సతి ఆ ఇత్యస్య పదం ఏకం షడ్భక్తం మూలం ధనం శేషం ధనం ఏకః తద్విమూలం ధన ద్వి ఇత్యనేన వక్తే సతి సంపూర్ణస్య కోష్ఠకం స్వీకృత్య అత్ర మూలాంతరస్య స్వరూపాల్పత్వాత్ షష్టిగుణం విధాయాధయో అవయవః సాధ్యః ఇతి ఉపపన్నం భవతి. భవతు నామ ఇదానిమగ్రే అర్థ అథ వర్గాంకభిన్నానాం సదస్త్యాంకాత్మకం పదం ఇది భ్రమో విమూఢానాం బహూనామస్తి తత్ర తు సూక్ష్మం కుట్టకరీత్యాతం విచారం శృణు తత్వతః ఇతి వదతి ఆచార్యః. ఆర్యభాస్కర ముఖ్యైస్తు పూర్వైర్నైవ కృతోస్తి యః ఇతి. అస్య కించిత్ సరళార్థః జ్ఞేయః. మూలం తావత్ ద్వివిధం రేఖాత్మకం అంకాత్మకం చేతి. తత్ర రేఖాత్మకం మూలం యేషాం తే తు అవర్గాంకాః వర్గాంకాశ్చ. అంకాత్మకం మూలం యేషాం తే తు వర్గాంకాః ఏవ. యథా భూవేదనవాదయః ఏకం చత్వారః నవ షోడశ పంచ వింశతిః ఇతి యేషాం చ అంకాత్మకం మూలం న విద్యతే తే తు అవర్గాంకాః ద్వి-త్రి పంచాదయః ద్వి-త్రి పంచ తస్మాత్ వర్గాంకస్య పదద్వయస్య అవర్గాంకస్య ఏకం రేఖాత్మకం పదమితి. నను అవర్గాంకానాం మధ్యే యథా పంచానామూలానయన విచారే ద్విరాశివర్గః పంచాల్పః త్రిరాశివర్గాః పంచాధికః ఇతి. మూలాధిక్యకల్పనే చ వర్గాధిక్యదర్శనాత్ పూర్వదృష్టన్యూనవర్గాదంతరమేకస్మాత్ ద్రష్టాధికవర్గస్య తత్సమత్వం వినా అనుపపన్నత్వాత్ ద్విరాశేరధికాంకేషు నిరాశే న్యూనాంకేషు యః కశ్చిదంకావయవః సదస్తి తం సూక్ష్మధియా సంగ్రహ్య తద్వర్గోపి పంచసమ స్యాత్. కథం తత్ర తన్మూలాసంభవో యుక్తాభావాదితి యత్తు అవర్గాంకానాం ద్వి త్రి పంచ ఇత్యేతేషాం మూలముచ్యతే తదభిన్నం భిన్నం వా. అభిన్నవర్గే వర్గాంకరూపత్వాత్ ఏతేషాం తు అవర్గరూపత్వాత్ అభిన్నమూలాసంభవః అథ భిన్నాంకః స్వగుణితో భిన్నత్వం నజహాతి ఇతి యుక్త్యా సుప్రసిద్ధత్వాత్ భిన్నాంకవర్గే భిన్నత్వావశ్యం భావాత్ ఏతేషాం తు అభిన్నత్వాత్ యద్వా యో హి యం నిశేషం హరతి తద్వర్గోపి నిశేషం హరతి ఇతి ద్విరోధేన యో హి యం న హరతి నిశేషం తద్వర్గోపి న తద్వర్గం నిశేషం హరతి ఇతి నిశ్చయాత్ భిన్నాంకవర్గే భిన్నత్వా హానిః. యథా పంచ అయం చతుర్దశ ఏనం నిశేషం న హరతి ఇతి పూర్వభాగే లబ్ధం ద్వయం శేషం చత్వారః షష్ట్యా గుణం తచ్చ చత్వారింశదధికం ద్విశతం తేనైవ పంచభక్తం లబ్ధం అష్టచత్వారింశత్. ఏవం షష్ట్యంశకల్పనయా సవయవాంకః ద్వి ఖండే కృతే అష్టచత్వారింశదితి. అస్య వర్గోయం సప్త పంచాశత్ చతుర్వింశతిః అత్రాయం ద్వి ఏకోనపంచాశత్ వా గృహీతా సవయవాంకః. అస్య వర్గోయం సప్త షట్పంచాశత్ ఏకం అయం వా గృహీతః ద్వి పంచాశత్. అస్య వర్గోయం అష్ట ఏకం చత్వారింశత్ ఇతి. పునశ్చ అగ్రే ఇదానీం ఉచ్యతే అథ పంచదశ అవయవగ్రహణేన అష్టాధికవర్గం ఇత్యభిన్నాష్టన్యథా అనుపపత్య పంచాశదల్పః ఊనపంచాశదధికో అవయవః కశ్చిత్ భవితుమర్హతి ఇతి చేన్న. ఆదృశ సూక్ష్మ పరంపరయా బహ్వ్యగ్రహణేపి వర్గే న్యూనతాం అధిక సంభావనయా తదసమత్వాత్ తేన నకోప్యత్ర అవయవః కల్పయితుం ఉంధితో యేన వర్గేతు అభిన్నాష్ట సమత్వం. యథా సవయవాంకః అ ధనం క షష్టిభక్తం
तर्हि आ का भक्तम् अस्य वर्गः अवर्गः, द्वि आ का कवर्गः अत्र कवर्गः अयम् अन्त्य अवयववर्गः, चेत् षष्टिभक्तः शुध्यति तदैव अन्त्यावयव हनि हनानि अर्थात् पूर्णा लब्धि। परन्तु ईदृशः षष्ट्यन्तर्गतो अङ्कः त्रिंशदेव, यतः त्रिंशद्वर्गः तत्तु पञ्चशतमिति, अतः नवशतं षष्टिभक्तं तत्र पञ्चदश एव। अन्य अङ्ककल्पने न हि षष्ट्या निरग्रा लब्धिः, अथ तथा कल्पनया अन्त्यखण्डनाशेऽपि मध्यखण्डम्। तर्हि द्वि आका तत् षोडशभिः युक्ते सति, द्वि आ त्रिंशद्भिः गुणिते सति, पञ्चदशभिर्युक्ते सति। अत्रेदं षष्टिभक्तं सत् अत्रत्यपूर्वखण्डं विंशतिः त्रिंशद्गुणितं किं शुद्धमेव। अपरखण्डं तु पञ्चदश न हि षष्ट्या विद्यते, अतः उपपन्नं सर्वं यत्र भिन्नाङ्के हरो भाज्यादिकस्तत्र तद्वर्गेऽपि स तदाधिकम् एवेति नात्र तद्भिन्नत्वे अस्माकं विप्रतिपत्तिः। अल्पत्वे तु अपरवर्ति अनयोः अपवर्तितयोः वा भाज्यहारयोः फल्यं तुल्यमिति तावदस्ति। तेन अनपवर्तित अपवर्तित भिन्नाङ्कयोः तुल्यसावयवफलेन तद्वर्गयोरपि तुल्यफलत्वात् भिन्नाङ्कभाज्यहारयोः स्वतो दृढत्वाभावेऽपि दृढापवर्ताङ्केन पूर्वं दृढत्वं विधाय तद्वर्गे भिन्नत्वम् अभिन्नत्वं वा सम्भवति इति। स यथा दृढभाज्यस्य खण्डद्वयम्, दृढहरणे यावन्निःशेषं भाज्यं तावदेकं, शेषमपरं तच्चापि दृढवाज्यवत् दृढम्। अन्यथा शेषहरयोः अपवर्तनसम्भवकल्पनेन दृढहरनिःशेषभजनार्ह दृढभाज्यखण्डस्य दृढहरसजातीयत्वेन तस्याप्यपर्तन अपवर्तनसम्भवात् शेष तद्योगरूपदृढभाज्यस्य सर्वथा सर्वथा अपवर्तनसम्भवेन दृढभाज्यहारयोरपि पुनः अपवर्तनप्रसक्ता तद्दृढत्वसिद्धेर्वैश्या अपवृत्तेः इति। यथा किल दृढभाज्यं तदधिकं दृढहारेण, तदा दृढभाज्यः दृढहारेण भक्तः, तदा लब्धिः धनं शेषं दृढहारेण भक्तम्। एवं स्यात् अत्र शेषस्य दृढहारम् अस्य च मिथो दृढत्वं, यदि नैवं तदा कल्प्यते अपवर्तनाङ्कः, तदा शेषः अशेषः इति अनेन गुणिते। तथा दृढहारः तत् अंशेन दृढहारेण च गुणितः। अतः पूर्वस्वरूपं दृढभाज्यं दृढहारेण भक्तं, लब्धिः धनम् अश इति एकम् एकवर्गः, तदपि अंशेन दृढहारेण एकवर्गेण भक्ते सति। लब्धिः अंशः दृढहारः तस्य वर्गैक्यं, पुनश्च धनम् अंश अंशेन एकवर्गेण तत्र अंशस्य दृढहारस्य च एकवर्गेण भक्ते सति, तस्य सूत्रस्य पूर्तिर्भवति। अथास्य खण्डद्वयात्मकदृढभाज्यस्य वर्गे सम्भवन्ति त्रीणि खण्डानि। दृढहरेण यावन्निःशेषभजनार्हं तत्तुल्यमेकं, तद्दृढशेषविघ्नघातात्मकं च द्वितीयं, दृढशेषवर्गतुल्यं हि तृतीयम्। एवं खण्डत्रयात्मकभाज्यवर्गे प्रत्येकखण्डेषु तद्योगे वा यदि दृढहरवर्गेण निःशेषभजनं तर्हि भिन्नत्वेऽपि मूलाङ्कस्य वर्गे तु अभिन्नत्वं सङ्गच्छते। तथा हि प्रथमखण्डस्य निःसंशयं दृढहरवर्गसजातीयत्वेन तेन तच्छुद्धिः स्यादेव। पुनः द्वितीयखण्डस्यापि कदाचित् यत् तेन शुद्धिः, तर्हि तृतीयखण्डस्य दृढावशेषवर्गरूपस्य तद् हरालपशेषत्वेन दृढहरवर्गाल्पत्वात् तत् शुद्धत्वात् शुद्ध्याभावात्
ಖಂಡತ್ರಯಾತ್ಮಕ ದೃಢ ಭಾಜ್ಯವರ್ಗೇ ದೃಢಹರ ವರ್ಗೇಣ ನೈವ ತತ್ರ ನಿಶೇಷ ಭಜನಂ ಇತಿ. ಪುನಃ ಕ ಇತ್ಯಸ್ಯ ದ್ವಿತೀಯ ಖಂಡಸ್ಯ ದೃಢಹರ ವರ್ಗೇಣ ಭಾಗೇ ಯದಿ ಶೇಷಂ ಸ್ಯಾತ್ ತರ್ಹಿ ತಚ್ಛೇಷಸ್ಯ ತೃತೀಯ ಖಂಡಸ್ಯ ದೃಢಶೇಷವರ್ಗರೂಪಸ್ಯ ಪ್ರತ್ಯೇಕಂ ದೃಢಹರವರ್ಗೇಣ ಶುದ್ಧ್ಯ ಭಾವೇ ಅಪಿ ತದ್ ಯೋಗೇತ್ವಸ್ತಿ ನಿಶೇಷ ಭಜನ ಸಂಭಾವನಾ ಇತಿ. ಅಸ್ಯ ಸ್ಪಷ್ಟರೂಪೇಣ ಜ್ಞಾನಾರ್ಥಂ ಉಪಪತ್ತಿ ದ್ರಷ್ಟವ್ಯ. ದೃಢಭಾಗ ಇ ತದ್ದೃಢಹಾರೇಣ ಗುಣಿತೇ ಸತಿ ಶೇಷೇಣ ಯೋಜಿತೇ ಸತಿ ವರ್ಗೇ ಕೃತಂ ದೃಢಭಾಗವರ್ಗ ತರ್ಹಿ ಇ ದೃಢಹಾರವರ್ಗೇಣ ಗುಣಿತೇ ಸತಿ ದ್ವಿ ಇ ಇತ್ಯನೇನ ಯೋಜಿತೇ ಸತಿ ಪುನಶ್ಚ ದೃಢಹಾರೇಣ ಗುಣಿತೇ ಶೇಷೇಣ ಗುಣಿತೇ ಶೇಷವರ್ಗ ವರ್ಗೇಣ ಚ ಯೋಜಿತೇ ಸತಿ ತದಾ ಲಬ್ಧಿವರ್ಗೋ ವಿಚಾರ್ಯತೆ. ಅತ್ರ ಭಾಜ್ಯ ಪ್ರಥಮಖಂಡ ತರ್ಹಿ ಈ ವರ್ಗ ಗುಣಿತಂ ದೃಢಹಾರವರ್ಗ ಇದಂ ಪ್ರತ್ಯಕ್ಷಮೇವ ದೃಢಹಾರವರ್ಗ ಅನೇನ ವಿದ್ಯತೆ. ದ್ವಿತೀಯಂ ಖಂಡಂ ತು ದ್ವಿ ಇ ಗುಣಿತಂ ದೃಢಹಾರೇಣ ಗುಣಿತಂ ಶೇಷೇಣ ಚ ಇದಮೇಕಾ ದ್ವಿಗುಣಿತ ದೃಢಹರ ಸಮಂ ತದಪಿ ದೃಢ ದೃಢಹಾರಃ ಅನೇನ ವಿದ್ಯತೆ. ಅಥ ಶೇಷಃ ನ್ಯೂನಂ ದೃಢಹಾರೇಣ ಅಥ ಶೇಷವರ್ಗಃ ನ್ಯೂನಂ ದೃಢಹಾರವರ್ಗೇಣ ಅಥೋತ್ರ ತೃತೀಯ ಖಂಡಂ ಶ ವರ್ಗಃ ಕಥಮಪಿ ದೃಢಹಾರವರ್ಗೇಣ ಅನೇನ ನಹಿ ಛೇದಿತುಂ ಶಕ್ಯತೆ. ಅನೇನ ಕ ಏತತ್ಪರ್ಯಂತಮೇವ ಉಪಪನ್ನಂ ಅಥ ಚೇತ್ ಭಾಜ್ಯ ದ್ವಿತೀಯ ಖಂಡೇ ದ್ವಾದಶ ಈ ಗುಣಿತೆ ದೃಢಹಾರ ಗುಣಿತೆ ಶೇಷ ಗುಣಿತೆ ಅಸ್ಮಿನ್ ದೃಢಹಾರವರ್ಗೇ ಅನೇನ ಭಕ್ತಂ ಶೇಷಂ ತದಾತು ತದ್ ದ್ವಿತೀಯ ಖಂಡಂ ತು ಈ ದೃಢಹಾರವರ್ಗೇಣ ಗುಣಿತೆ ಶೇಷೇಣ ಯೋಜಿತೆ ಸತಿ ಏವಂ ಸ್ಯಾತ್. ತೃತೀಯ ಖಂಡಂ ತು ಶೇಷವರ್ಗ ಇತ್ಥಮೇವ ಅತ್ರ ದ್ವಿತೀಯ ಖಂಡಸ್ಯ ಆದ್ಯರೇಖಾಂಕಿತ ಖಂಡಂ ದೃಢಹಾರವರ್ಗ ಅನೇನ ಛಿನ್ನಂ ಭವತ್ಯೇವ ಅವಶಿಷ್ಟಂ ಶೇಷಂ ಮಾತ್ರಮಿತಿ. ತತ್ರ ಚೇತ್ ಶೇಷಃ ಶೇಷವರ್ಗೇಣ ಯೋಜಿತಃ ಇದಮಪಿ ದೃಢಹಾರವರ್ಗ ಅನೇನ ಛಿನ್ನಂ ತದಾಪ್ಯಸ್ತಿ ನಿಶೇಷ ಭಜನ ಸಂಭಾವನೇತಿ ಖ ಪರ್ಯಂತಂ ಉಪಪನ್ನಂ. ಗ್ರಂಥಕಾರಃ ಪರಮಿಯಂ ತದೈವಂ ಸ್ಯಾತ್ ಯದಿ ದ್ವಿತೀಯ ಖಂಡೋತ್ಥ ಶೇಷೋ ಅನಹರವರ್ಗ ಸಮಃ ತೃತೀಯ ಖಂಡಾತ್ಮಕೋ ದೃಢಶೇಷವರ್ಗ ಸ್ಯಾದ್ ಯೋಗೇ ಚ ದೃಢಹರವರ್ಗ ಸಮತ್ವೇನ ದೃಢಹರವರ್ಗೇಣ ಸಂಶುದ್ಧ್ಯ ದೃಢಭಾಜ್ಯವರ್ಗೇ ನಿಶೇಷ ಭಜನಂ ಸ್ಯಾತ್. ಗ ತಥಾತ್ವೇ ದೃಢಶೇಷವರ್ಗಸ್ಯ ಶೃಣು ಸವಿಸ್ತಾಂ ವಿಚಾರಮೇನಂ ಇತಿ. ವಾ ಭಾ ಪೂರ್ವೋಕ್ತ ಶೇಷ ಏಕಂ ಧನಂ ಶೇಷವರ್ಗೇಣ ತರ್ಹಿ ದೃಢಹಾರವರ್ಗ ಶೇಷಃ ದೃಢಹಾರವರ್ಗ ಶೇಷೈಕೇನ ಋಣಂ ಕ್ರಿಯತೆ ತರ್ಹಿ ತದುತ್ಪದ್ಯತೆ ಇತಿ. ಪುನಶ್ಚ ವಿಷಯೇಶ್ಮಿನ್ ಗ್ರಂಥಕಾರೇಣ ಕಿಂಚಿತ್ ಕಥಿತಂ ತದಪಿ ಅಸ್ಮಾಭಿಃ ದ್ರಷ್ಟವ್ಯಂ. ಅಗ್ರೇ ಚ ಅಸ್ತೀಹ ದೃಢಹರಸಜಾತೀಯಂ ದ್ವಿತೀಯ ಖಂಡಂ ತಸ್ಯೈಕಾದಿಗುಣಿತ ದೃಢಹರ ರೂಪತ್ವಾ ದೃಢಹರವರ್ಗೋಪಿ ದೃಢಹರಸಜಾತೀಯಸ್ತೇನ ತಸ್ಯ ಭಾಗೇ ಯಚ್ಛೇಷಂ ತದವಶ್ಯಂ ದೃಢಹರಸಜಾತೀಯಂ ತದೂನಹರವರ್ಗೋಪಿ ದೃಢಹರಸಜಾತೀಯ ಏವ. ತೇನ ಏತಾದೃಶತ್ವರೂಪೇಣ ತೃತೀಯ ಖಂಡಸ್ಯ ಕಲ್ಪನೆ ತದ್ರೂಪದೃಢಶೇಷವರ್ಗೋ ದೃಢಹರಸಜಾತೀಯ ಸಿದ್ಧ್ಯತಿ. ಘ ಸಾಜಾತ್ಯಂ ಅತ್ರೈಕಾದಿಗುಣಿತ ದೃಢಹರರೂಪತ್ವಾತ್ ಪ್ರವೃತ್ತೇತು ನೀಚವ ಸಂಯುಕ್ತಃ ತಥಾ ಹಿ ತಾವತ್ ಹರಸಜಾತೀಯಸ್ಯ ತೃತೀಯ ಖಂಡಸ್ಯ ಅವರ್ಗತ್ವೇ ತತ್ತುಲ್ಯತ್ವೇನ ದೃಢಶೇಷವರ್ಗೇ ಬಾಧಿತ ಏವ. ತತ್ರ ದ್ವಿತೀಯ ಖಂಡಂ ದ್ವಿ ಇ ಶೇಷಗುಣಿತಂ ದೃಢಹಾರಗುಣಿತಂ ಚ ಅತ್ರ ದ್ವಿ ಇ ಶೇಷಃ ಇ ತುಲ್ಯಃ ದ್ವಿ ದ್ವಿತೀಯ ಖಂಡಃ ಇ ದೃಢಹಾರಗುಣ್ಯಃ. ಅತ್ರ ಚೇತ್ ಇ ಅಧಿಕಂ ದೃಢಹಾರೇಣ ತದಾ ಇ ಏಕವರ್ಗಃ ಧನಂ ದೃಢಹಾರಃ ದೃಢಹಾರೇಕವರ್ಗಃ ತೇನ ಭಕ್ತಃ ತದಾ ಲ ಧನಂ ಶೇಷೈಕೇನ ದೃಢಹಾರೇಣ ದೃಢಹಾರೈಕ್ಯವರ್ಗೇಣ ಚ ಭಕ್ತಂ. ಈ ವರ್ಗಃ ಗುಣಿತಂ ದೃಢಹಾರೇಣ ತರ್ಹಿ ಲ ಗುಣಿತಂ ದೃಢಹಾರವರ್ಗೇಣ ಶೇಷವರ್ಗೇಣ ಇತ್ಯನೇನ ತುಲ್ಯಂ. ಪುನಶ್ಚ ಈ ಏಕಮಿತಿ ತತ್ ಗುಣಿತಂ ದೃಢಹಾರೇಣ ತರ್ಹಿ ಋಣಂ ಕೃತಂ
ल गुणितं दृढहारवर्गेण तर्हि शे शेषः इत्यवशिष्यते. पुनश्च दृढहारः इ ऋणं ल गुणितं दृढहारेण क्रियते तर्हि शेषावशिष्यते. अनेन स्पष्टं भाज्य द्वितीयखण्डोत्थशेषं दृढसजातीयमिति घ पर्यन्तम् उपपन्नम्. अथैवं द्वितीयखण्डोत्थशेषोनितस्य दृढहरवर्गस्य तुल्यं चेत् भाज्यस्य तृतीयखण्डं शेषवर्गः. तदा अस्य च प्रत्यक्षवर्ग वर्ग व्यपयत्वात् द्वितीयखण्डोत्थशेषोन दृढवर्गस्य अवर्गसम्भवात्तयोः असाभ्यप्रसङ्गापत्तिस्फुटमेव. क्षेत्रप्रदर्शनं किञ्चित् द्रष्टव्यं. वर्गाः वर्गमूलं चत्वारि, चतुर्णां वर्गमूलं द्वि, नवानां वर्गमूलं त्रि, एकाशीते वर्गमूलं नव, षण्णवतितमेको एकशतस्य वर्गमूलं चत्वारि इति. भास्कराचार्यस्य लीलावत्यां यत् कथनं तत् त्यक्त्वान्त्याद्विषमात्कृतिं द्विगुणयेन्मूलं समेतद्धृते व्यक्त्वा लब्धकृतिं तदाद्यविषमाल्लब्धं द्विनिघ्नं न्यसेत्. पङ्क्त्यां षड्भक्तां पङ्क्तिहृते समेन्न विषमाद् व्यक्त्वाप्तवर्गं फलं पङ्क्त्यां तद्विगुणं न्यसेदिति मुहुः पङ्क्तेर्दलं स्यात् पदम्. अर्थात् अन्त्या विषमात्कृतं व्यक्त्वा मूलं द्विगुण एव, तद्धृते समे लब्धकृत्यं तदाद्यविषमाद् व्यक्त्वा लब्धं द्विनिघ्नं पङ्क्त्यां न्यसेत्. समे पङ्क्तिहृते अन्यविषमात् आप्तवर्गं फलं व्यक्त्वा तद्विगुणं पङ्क्त्यां न्यसेत् इति मुहुक्रिया कार्या, तदा पङ्क्तेः फलं पदं स्यात्. इदानीं वर्गमूलं पदमिति अङ्कात्मकं वर्गाङ्काः, रेखात्मकम् अवर्गाङ्काः इति पूर्वमपि कथितम्. मूलं तावत् द्विविधं, रेखात्मक अङ्कात्मकं चेति तत्र रेखात्मकं मूलं येषां ते तु अवर्गाङ्काः, अङ्कात्मकं मूलं येषां ते तु वर्गाङ्काः, यथा एकं, चत्वारि, नव, षोडश, पञ्चविंशतिः इति. अङ्कात्मकं येषां मूलं विद्यते भूवेदनावादयः ते तु वर्गाङ्काः, द्वित्रिपञ्चादयः एतावन्ति एव. इमे विषयाः कथिताः. पुनः अस्य पाठस्य सारांशिका. प्रथमं समद्विघातः कृतिरुच्यते, अर्थात् अष्टौ इत्यस्य वर्गः चतुष्षष्टिरिति. द्वितीयं मूलं नाम वर्गमूलं द्विविधं भवति, रेखात्मकम् अङ्कात्मकम्. रेखात्मकं मूलं येषां ते तु अवर्गाङ्काः, द्वित्रिपञ्चादयः. अङ्कात्मकं मूलं येषां ते तु वर्गाङ्काः, भूवेदनवादयः. तृतीयम् अन्त्याद्विषमात् कृतं व्यक्त्वा मूलं द्विगुणयेत् तद्धृते समे लब्धकृतं तदाद्यविषमात् व्यक्त्वा लब्धं द्विनिघ्नं पङ्क्त्यां न्यसेत्. समे पङ्क्तिहृते अन्यविषमात् आप्तवर्गं फलं व्यक्त्वा तद्द्विगुणं पङ्क्त्यां न्यसेत् इति मुहुः क्रियाकार्या, तदा पङ्क्ते दलं पदं स्यात्. अग्रिमम् अत्र तावत् कल्प्ये अवर्गाङ्कः अ, किल रेखात्मकं तावत् पदं प, अस्य आसन्नमूलं तु क, परन्तु अत्र क इति न्यूनं प इत्यनेन, अतः कारिणं क इ, क पारिणम् इ इत्यनेन. अत्र विचार्यते आ कवर्गेण भक्ते सति प एवं स्यात् इति एतावत् पूर्वमेव कथितमस्ति, भवद्भिः तत्र पाठे द्रष्टव्यम्. अतोत्र आसन्नपद तल्लब्ध्योश्च योगार्थं वास्तवपदादधिकं पूर्वासन्नपदापेक्षया, अग्रे पूर्वासन्नपदापेक्षया निकटवर्ति च, अत एव सूक्ष्मम्, अत एव तत् सूक्ष्मं भविष्यति. तथा च पुनः तावत् सूत्ररीत्या अस्माभिः यत् पूर्वं प्रतिपादितं तस्य एव दर्शनं भवद्भिः कर्तव्यम् इति एतावदुक्त्वा अहं विरमामि. धन्यवादः.